सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डाशुभदास्तु मे। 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 सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां। कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां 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 कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं। रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं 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 रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डाशुभदास्तु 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 मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च। दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च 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 दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। प्रवरारूढा चन्दकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता। पिण्डजा प्रवरारूढा चन्दकोपास्त्रकैर्युता।